नमस्ते शुभसन्ध्यामित्राणि। यदि भवन्तः कदाचित् पद्यं पठन्ति चेत् पद्यपाठनस्य शैली पुनश्च गद्यपाठनस्य शैली उभयोः मध्ये बहु प्रभेदं भवति। किमर्थमित्युक्ते गद्यशिक्षणे भवन्तः प्रत्यक्षपद्धति अथवा व्याकरण अनुवादपद्धति एतेषां प्रयोगं पश्यन्ति, किन्तु यदा पद्यशिक्षणं भवति, पद्यस्य पाठनं भवति, तदर्थं कस्य आवश्यकमस्ति? अन्वयपद्धत्याः। अद्य वयं चर्चां कुर्मः अन्वयपद्धति इत्युक्ते का, अन्वयपद्धत्याः कति सोपानानि सन्ति, अन्वयपद्धति कति भागेषु विभक्ता भवति, एतस्य के गुणाः सन्ति, के दोषाः सन्ति, एतेषु सर्वेषु विषयेषु अद्य वयं विस्तृतरूपेण चर्चां कुर्मः एव। तर्हि अचिरात् एव आरम्भं कुर्मः अन्वयपद्धतिविषये। ये खलु नूतनाः सन्ति ते अत्र इन्स्टाग्राम् मध्ये अनुकरणं कर्तुम् अर्हन्ति। अत्र अहं संस्कृतनियुक्तिसम्पर्कीयसूचना प्रत्यहं प्रेषयामि। पुनश्च यदि भवन्तः सीटेट् अथवा OSTT OTT अथवा किमपि शिक्षकपात्रतापरीक्षार्थं यदि सिद्धतां कुर्वन्ति, तस्य PDF प्राप्तिनिमित्तं भवन्तः टेलिग्राम् मध्ये प्रविष्टुं शक्नुवन्ति। तर्हि आरम्भं कुर्मः। एतावत्पर्यन्तं वयं व्याकरणानुवादपद्धतिं पठितवन्तः, प्रत्यक्षपद्धतिं किं ज्ञातवन्तः, परोक्षपद्धतिः अपि दृष्टवन्तः। अद्य अन्वयपद्धतिं पठामः। परवर्तिसमये व्याकरणशिक्षादानार्थम् आरोह अवरोह पद्धतिविषये चर्चां कुर्मः एव। पश्यन्तु, अन्वयपद्धति इत्युक्ते प्रारम्भिकसमये किम् अस्ति एतत् ज्ञातव्यम् अस्ति। संस्कृतभाषायां कविताकृतिपदसंयोजनश्लोकः उच्यते। श्लोकः इत्युक्ते किम्? एतत् कदाचित् प्रश्नः आगच्छति एव। कविताकृतिपदसंयोजना एव किम् उच्यते? श्लोकः इति उच्यते। कवितारूपेण यदि पदानां वर्गीकरणं वयं कुर्मः, पदानां स्थापनं वयं कुर्मः, तर्हि तत् किम् उच्यते? श्लोकः इति उच्यते। श्लोके पादसङ्ख्या 4 भवति। यदि एकं श्लोकं भवन्तः पश्यन्ति, श्लोके तस्य पादसङ्ख्या किम् अस्ति? 4 अस्ति। अत्र एकं श्लोकः अस्ति, पश्यन्तु। अत्र 4 पादाः सन्ति। यथा जलबिन्दुनिपातेन क्रमशः पूर्यते घटः, सकर्म सर्वविद्यानां धनस्य च धर्मस्य च। अर्थात् यत्र यत्र अहं विरामं नयामि तत्र तत्र एकः पादः भवति। अवगच्छन्ति? अनुष्टुप् छन्दे एव अधिकाधिकश्लोकाः रचिताः अपि भवन्ति। प्रश्नोपि एषः प्रश्नोपि आसीत् पूर्वम्, अतः साक्षात् वाक्यमेव अहम् अत्र स्थापितवान्। श्लोके पादसङ्ख्या 4 भवति। अन्वयपद्धतिः साहित्यपद्यपाठनार्थमेव आवश्यकी भवति। गद्यपाठनार्थम् एषा पद्धतिः न भवति एव। गद्यपाठनार्थम् अन्वयपद्धत्याः प्रयोगमेव कर्तुं न शक्नुमः वयं, किन्तु पद्यपाठनार्थम् अन्वयपद्धत्याः आवश्यकम् अत्यन्तं महत्त्वपूर्णं भवति एव। अन्वयं विना गद्यं पाठयितुं शक्यते, पद्यं तु असम्भवः एव। अन्वयं विना गद्यं तु निश्चयेन पाठयितुं शक्नुमः, यतोहि तदर्थं प्रत्यक्षपद्धतिः अस्ति, व्याकरण अनुवादपद्धतिः अथवा भण्डारकरपद्धतिः अस्ति। किन्तु पद्यं पाठनार्थम् अन्वयपद्धतिः अत्यन्त आवश्यकी भवति। पद्यशिक्षणे न तु प्रत्यक्षपद्धतिः चलति, न हि परोक्षपद्धतिः अपि। परोक्षपद्धत्याः प्रयोगं कर्तुं शक्नुमः, किन्तु अनुवादपद्धतिः अपि न चलति। यदि एतेषां पद्धतीनां प्रयोगं कुर्मः तर्हि अर्थस्य अनर्थं भवति। अतः पद्यशिक्षादाने अन्वयपद्धतिः आवश्यकम् अत्यन्तं महत्त्वपूर्णं भवति। गद्ये कर्ता कर्म क्रिया च क्रमशः भवन्ति, पद्ये तथा न भवन्ति। पश्यन्तु, गद्यं यदि एकं भवन्तः पश्यन्ति, तत्र कर्ता क्रिया कर्म एते सर्वे क्रमानुसारेण भवन्ति। यथा उदाहरणमेकमत्र अहं दर्शयामि, पश्यन्तु। अत्र एतद् गद्यवाक्यमस्ति। अथ रामहिया किञ्चित् अवाङ्मुखः सन् तु प्रहुष्टजनसम्पूर्णं सुविभूषितं स्ववेश्म प्रविवेश। प्रारम्भिकसमये कर्ता अस्ति, अन्तिमे क्रिया अस्ति। एतद् गद्ये अस्ति। गद्ये पश्यन्तु सर्वे क्रमानुसारेण सन्ति, किन्तु पद्ये पश्यन्तु प्रविवेश इति प्रारम्भिकसमये क्रियापदम् अस्ति। रामः अनन्तरं कर्तृपदम् आगच्छति, अन्तिमे सुविभूषितम् इति भवति। अतः एतस्मिन् क्षेत्रे वयं किं कर्तुं न शक्नुमः इत्युक्ते, एतस्मिन् क्षेत्रे वयं यतोहि पद्ये कर्ता कर्म क्रिया एते सर्वे क्रमानुसारेण न भवन्ति, अतः तत्र वयम् अन्वयपद्धत्याः प्रयोगं कर्तुं शक्नुमः एव। किन्तु गद्ये कर्ता कर्म सर्वे क्रमानुसारेण भवन्ति, अतः तथा कष्टं न भवति एव। परवर्तिबिन्दुः पश्यन्तु। भाव अवगमनाय कर्तृकर्मक्रियादीनां क्रमेण संस्थापनम् एव अन्वयः। इत्युक्ते भावप्राप्तिनिमित्तं कर्ता कर्म क्रिया एतेषां क्रमानुसारेण स्थापनमेव किम् उच्यते? अन्वयः इति। अन्वयः इत्युक्ते पद्यस्य गद्यरूपमेव उच्यते अन्वयः इति। पद्यरूपेण किं भवति? कर्ता कर्म एते सर्वे अत्र तत्र भवन्ति, भिन्न भिन्न भवन्ति, किन्तु
यदा अन्वयपद्धत्याम् आगच्छामः तस्मिन् समये किं भवति, एते सर्वे अपि एकत्रीभूय एव भवन्ति एव, एकस्मिन् स्थाने एव भवन्ति। इत्युक्ते क्रमानुसारेण भवन्ति, पद्ये क्रमानुसारेण न भवन्ति, किन्तु अत्र क्रमानुसारेण भवन्ति एव। अस्तु, अग्रे पश्यामः। अनया पद्धत्या साहित्यपद्यपाठनं सुगमं भवति। सुगमम् इत्युक्ते सरलं भवति। यदि वयम् अन्वयपद्धत्या प्रयोगं कुर्मः, अन्वयपद्धतिद्वारा किं भवति, संस्कृतपद्यशिक्षादानम् अत्यन्तं सरलं भवति। अतः पद्यं शिक्षणं वयम् एतेन अनया पद्धतिद्वारा कर्तुं शक्नुमः एव। अग्रे पश्यामः। यथा अत्र भवन्तः पश्यन्तु, केचन श्लोकाः सन्ति। प्रथमश्लोकं तु मया उक्तमेव। परवर्ती अस्ति, उपदेश हि मूर्खाणां प्रकोपाय न शान्तये, पयपानं भुजङ्गानां केवलं विषवर्धनम्। अत्रापि भवन्तः पश्यन्तु, किं कर्ता कुत्र अस्ति, क्रियापदं कुत्र अस्ति, किमपि ज्ञानं न भवति। अतः एतत् पद्यं पाठनार्थम् अन्वयपद्धतिः आवश्यकम् अस्ति एव। तृतीयं श्लोकमस्ति, पश्यन्तु। नारिकेलसमाकारा दृश्यन्ते अपि हि सज्जनाः, अन्ये बदरिकाकारा बहिरेवो मनोहरः। दृश्यन्ते इति क्रियापदं मध्ये अस्ति, सज्जनाः इति तु अन्ते अस्ति। अतः कर्ता कर्म भिन्नभिन्नस्थाने भवन्ति। पुनश्च पठनसमये पश्यन्तु, अहं यत्र यत्र विरामं नयामि तत्र तत्र एकः पादः भवति, अर्थात् श्लोके पादसङ्ख्या कति भवति, 4 इति भवति। विगतवर्षे प्रश्नः आसीत् एव। तदर्थं किमस्ति, अन्वयनिमित्तं किं करणीयमस्ति न, विशेषणं पुरस्कृत्य विशेषं तदनन्तरं कर्तुकर्म क्रियायुक्तेन युक्तम् एतत् अन्वयलक्षणम्। अन्वयस्य लक्षणं किमिति वदति, अन्वयलक्षणं किं भवति, विशेषणं पुरस्कृत्य विशेषं तदनन्तरं। प्रारम्भिकसमये विशेषणपदम् अन्वेषणं कुर्वन्तु, परवर्ती समये विशेषपदं, परवर्ती समये कर्तु कर्म क्रिया इत्यादीनां योजनं करोतु, स्वयमेव उत्तरम् आगच्छति, अन्वय इति भवति। अवगच्छन्ति किल। विशेषणं प्रारम्भिकसमये पश्यन्तु, तदनुगुणं विशेषपदं योजयतु, अनन्तरं कर्तु कर्म क्रिया एतेषां योजनं करोतु, अन्वय स्वयमेव भवति। अत्र सोपानं किं वदति, प्रारम्भिकसमये कर्तृपदं पश्यतु, क्रियां पश्यतु, कर्तानुसारं क्रियायाः अपि योजनं करोतु। कर्ता यदि प्रथमविभक्ति एकवचनम् अस्ति चेत् क्रिया अपि एकवचनं भवति, कर्ता यदि बहुवचने अस्ति क्रिया अपि बहुवचनं भवति। तदनुसारं पुरुषं वचनानाम् अपि किं योजनं कुर्वन्तु। यदि प्रथमपुरुषे अस्ति कर्तृपदं तर्हि क्रियापदमपि किं भवति, तद्वदेव प्रथमपुरुषे भवति। यदि तत्र मध्यमपुरुषः, अत्रापि मध्यमपुरुषं भवति। तत्र यदि कर्ता उत्तमपुरुषे अस्ति, अत्रापि क्रियापदमपि अथवा वचनानुसारमपि उत्तमपुरुषे एव भवति। अनन्तरं कर्मपदं योजयतु, पुनश्च विशेषणम् असमापिका क्रिया अन्ते अवशिष्टानि योजयतु एव। अन्वयपद्धतिः यदि वयं पश्यामः, अन्वयपद्धतिः मुख्यतः द्विविधं भवति। एकमस्ति दण्डान्वयः, द्वितीयमस्ति खण्डान्वयः। अग्रे पश्यामः, किं नाम दण्डान्वयः, किं नाम खण्डान्वयः, एतेषां विषये चर्चामेव अग्रे कुर्मः एव। एतत् सर्वेषां स्मरणे अभवत् एव। गद्यपाठनार्थम् अन्वयपद्धतिः न आवश्यकी, अपि तु पद्यपाठनार्थमेव अन्वयपद्धतिः आवश्यकं भवति एव। प्रारम्भिकसमये पश्यन्तु, दण्डान्वयपद्धतिः अस्ति। दण्डान्वयपद्धतिमध्ये किं वदति, आदौ विशेषणं योज्यं विशेषं तदनन्तरं त्वालमुन् प्रत्यय प्रभृतिम् एव दण्डान्वयः भवेत्। अत्र वदति आदौ विशेषणं योज्यं, परवर्ती समये विशेषं। दण्डान्वयनिमित्तम् एकं श्लोकं किं प्रसिद्धम् अस्ति, प्रारम्भिकसमये विशेषणं योजयतु, परवर्ती समये विशेषपदं योजयतु, अनन्तरमेव त्वा लमूल् एते प्रत्ययान् योजनं करोतु, अनन्तरं दण्डान्वयपद्धतिः स्वयमेव भवति। वदति अत्र दण्डान्वयपद्धतिमध्ये दण्ड इति शब्दस्य प्रारम्भिकसमये अर्थम् अवगच्छन्तु। यथा दण्डरेखामध्ये भवति, तद्वद् एव श्लोकस्य अर्थः एकस्मिन् रेखामध्ये वक्तव्यमस्ति, तदेव दण्डान्वयः इति उच्यते एव। अतः प्रारम्भिकसमये किं करणीयं, विद्यमानप्रधानवाक्यम् अन्वेषणीयं। प्रधानवाक्यार्थं क्रियापदम् अन्वेषणं करोतु, कर्तृपदम् अन्वेषणं करोतु, स्वयमेव अन्येषां ज्ञानं भवति एव। प्रधानवाक्यस्य अन्वेषणात् परं तत्र विशेषणः, विशेष्य इत्युक्ते कर्ता एव भवति, क्रियादीन्, पुनश्च अनन्तरम् असमापिकक्रिया, एतेषाम् अन्वेषणं करोतु। किं वदति, एकवारं पश्यन्तु, श्लोकेऽपि तद्वदेव उक्तमस्ति। प्रारम्भिकसमये विशेषणपदं पश्यन्तु, परवर्ती समये विशेष, तदनन्तरं किमस्ति, विशेष्यपद एव किं भवति, कर्ता इति भवति। अनन्तरं क्रिया इत्यादीन् पश्यन्तु, कः क्रियापदः अस्ति तत् पश्यतु, अन्ते असमापिकक्रियां पश्यतु। अनन्तरं ये खलु सन्ति कर्मपद, अनन्तरं स्वयं सर्वे आगमिष्यन्ति।
एवं रीत्या कर्तृकर्मक्रियादीनां माध्यमेन यत् अध्यापनं भवति तदेव दण्डान्वयपद्धतिः आश्रिता इति वक्तुं शक्यते। अर्थात् कर्तृ कर्म क्रिया इत्यादीनां योजनं कृत्वा एकस्मिन् रेखामध्ये संस्थाप्य या पठनशैली चलति, यत् पठनम् अस्माभिः पाठ्यते तत् पठनं किम् इति उच्यते, तत् पठनं दण्डान्वयः इति उच्यते। इत्युक्ते एकस्यां दण्डमध्ये एव कर्ता कर्म क्रिया इत्यादीनां संस्थापनमेव दण्डान्वयः इति उच्यते। पद्यखण्डं पूर्णवाक्ये अर्थे अर्थात् दण्डे बोद्धव्य। पद्यखण्डम् एकस्मिन् पूर्णवाक्ये यदि वयं वदामः तद् किम् उच्यते, दण्डः इति एव उच्यते। एतदेव सामान्यरूपेण आसीत् एव, भवन्तः ज्ञातवन्तः इति चिन्तयामि। अग्रे दण्डान्वयविषये सम्यक् रूपेण धारणा जाता इति चिन्तयामि। अग्रे पश्यामः। यदि भवन्तः कुत्रचित् कष्टम् अनुभवन्ति तर्हि अग्रे वदन्तु। दण्डान्वयपद्धतेः एकम् उदाहरणम् अत्र अस्ति, पश्यन्तु। प्रविवेशाथ रामस्तु स्ववेश्मसु विभूषितं प्रहुष्टजनसम्पूर्णं या किञ्चित् अवाङ्मुखः। अत्र प्रारम्भिकसमये पश्यन्तु, तत्र किं वदति न, प्रारम्भिकसमये विशेषणं पदं पश्यन्तु। विशेषणपदं तु नास्ति अत्र कोऽपि, अतः विशेष्य कः अस्ति, रामः विशेष्य अस्ति। राम इति विशेष्यपदम् अस्ति। तदनन्तरं किम् अस्ति, पश्यन्तु अत्र क्रियापदं किम् अस्ति, क्रियापदम् अत्र भवति प्रविवेश इति। रामस्य यदि पश्यामः चेत् रामार्थं यदि कश्चन पदस्य प्रयुक्तः भवति तदुच्यते अथ इति, प्रविवेशयुक्त अथ। अतः प्रारम्भिकसमये अथ, द्वितीय राम, अनन्तरं क्रियापदं प्रविवेश, अन्तिमे लेखनं भवति। अनन्तरम् एकमेकं पदं योजयतु एव। अनन्तरं किं वदति न, अव्ययपद त्वा तुमुन् प्रत्यययुक्तशब्द, अतः हिया इति आगच्छति। किञ्चित् अवाङ्मुखः, कीदृशरामः न, किञ्चित् अवाङ्मुखरामः। परवर्तिसमये वदति तु प्रहुष्टजनसम्पूर्णं, कीदृशं प्रकोष्ठं, स्ववेश्म इति शब्दस्य अर्थं भवति सुन्दरप्रकोष्ठं। सुन्दरप्रकोष्ठं प्रति प्रविशति। न, प्रकोष्ठसुन्दरं कथम् अभवत् इत्युक्ते प्रहुष्टजनसम्पूर्णं, बहुजनैः एव सुन्दरम् अभवत् एव। एवं प्रकारेण रामः प्रवेशं करोति इति वदति एव। अग्रे पश्यन्तु, इतोपि श्लोकद्वयम् अत्र अस्ति। अथ सीता समुत्पत्य वेपमाना च तं पतिम् अपश्यत् शोकसन्तप्तं चिन्ता व्याकुलित इन्द्रियम्। एतस्य अन्वय अत्र उल्लिखितः अस्ति। अथ सीता वेपमाना समुत्पत्य शोकसन्तप्तं चिन्ता व्याकुलित इन्द्रियं तं पतिम् अपश्यत्। यथा अहं दण्डान्वयपद्धतिमध्ये उक्तवान् तद्वदेव अत्रापि उल्लिखितः अस्ति, भवन्तः अपि द्रष्टुमपि अर्हन्ति एव। तृतीयं श्लोकं तद्वदेव अस्ति। तां दृष्ट्वा स हि धर्मात्मा न ससाको मनोगतं तं शोकं राघव सोढुं ततो विप्रुततां गतः। तृतीयश्लोकस्य अपि अन्वयः अधोभागे उल्लिखितः अस्ति, भवन्तः द्रष्टुं शक्नुवन्ति एव। एतत्तु आसीत् एव दण्डान्वयविषये। इतोपि किञ्चित् स्पष्टतां करोमि दण्डान्वयपद्धतिविषये। दण्डान्वयपद्धतिः किं वदति एव, विधि किं वदति। पद्यशिक्षणे अस्मिन् श्लोकस्य कविताया अर्थं सम्यक् ज्ञानं प्राप्यते। सारांशरूपेण वदामि, पश्यन्तु। सम्पूर्णं पद्यं वा कविता पूर्णगद्यरूपेण वाक्यपरिवर्तनं दण्डान्वयः इति उच्यते। दण्डान्वयः इत्युक्ते किं, सम्पूर्णं पद्यं वा कवितां गद्यरूपेण एव अथवा वाक्यरूपेण परिवर्तनीयमेव दण्डान्वयः इति उच्यते। दण्डान्वयस्य परिभाषा एवं प्रकारेण कथ्यते। गद्ये विशेषणं योज्यम् आदौ, क्षम्यताम्, आदौ स्थाने आद्य इति अभवत् एव। आदौ विशेषणं योज्यं विशेषं तदनन्तरम्। एतत्तु श्लोकं पूर्वम् उक्तवान्, पुनश्च न वदामि। दण्डान्वयविधौ किं भवति, व्याकरणसम्बन्धीय प्रश्नाः अधिकाधिकाः आगच्छन्ति। पद्यम् अथवा कविताशिक्षादाने दण्डान्वयपेक्षया किन्तु खण्डान्वयपद्धतिं यदि वयम् आचरामः तर्हि अस्माकं कृते बहु लाभदायकः भवति एव। इतोपि अर्थ अवगाहने क्लेशः न भवति। दण्डान्वयपद्धत्याम् अर्थस्य अवगाहने अस्माकं क्लेशः न भवति। विषयं सम्पूर्णरूपेण वयं ज्ञातुं शक्नुमः। श्लोकस्य भाव अवगाहनं सरलतया भवति एव। अतः एतत् त्रयं तत्र गुणः इति वक्तुं शक्नुमः एव। परवर्तिसमये अस्ति खण्डान्वयः इति। दण्डान्वयविषये तु वयं ज्ञातवन्तः, दण्डान्वयस्य के गुणाः सन्ति। अत्र भवन्तः दृष्टवन्तः, दण्डान्वयस्य एते गुणाः सन्ति। गुणाः इमे भवन्ति दण्डान्वयस्य, इत्युक्ते अर्थ अवगाहने क्लेशः न भवति, सम्पूर्णविषये ज्ञातुं वयं शक्नुमः, श्लोकस्य भावमपि सरलतया वयं प्राप्तुं शक्नुमः एव। पश्यन्तु, परवर्तिसमये अस्ति खण्डान्वयपद्धतिः। खण्डान्वयपद्धत्या नाम अनन्तरम् अस्ति यत् प्रश्नोत्तरविधिः इति। इत्युक्ते खण्डान्वयपद्धत्या अन्यनाम किमस्ति, प्रश्नोत्तरविधिः इति। बहुवारं प्रश्नः आगच्छति, खण्डान्वयपद्धत्या अपरनाम किं, तत्र किम् उच्यते, प्रश्नोत्तरविधिः इति। प्रधानं वाक्यं प्रारम्भिकसमये अन्वेषणीयम्। इत्युक्ते अत्रापि समानरूपेण अस्ति। अत्रापि प्रधानवाक्यं प्रारम्भिकसमये अन्वेषणं करोतु, अथवा क्रियापदम् अन्वेषणं करोतु, अनन्तरं प्रश्नान् योजयतु।
तदनु क्रियापदं निर्धारणीयं। प्रारम्भिकसमये अन्वयपद्धतिमध्ये एकं विषयं मनसि धातव्यम्। अत्र मुख्यवाक्यं किम् अस्ति एतत् पश्यन्तु। मुख्यवाक्यस्य दर्शनात् परं खण्डान्वयपद्धतिमध्ये क्रियापदस्य अन्वेषणं करोतु। दण्डान्वयमध्ये तत्र विशेषणं पदं पश्यतु, अनन्तरं विशेष्यपदं पश्यतु। खण्डान्वयमध्ये प्रारम्भिकसमये क्रियापदं निर्धारणं करोतु। प्रश्नान् एव समाधानद्वारा एव किं सम्पूर्णवाक्यस्य संशयस्य ज्ञानं सम्पादयितुं शक्नोति। प्रश्नान् एव पृष्ट्वा, यथा एवं भवति प्रश्नान् कृत्वा अग्रे श्लोकान् दर्शयामि। क्षणमेकं श्लोकान् प्रदर्शयामि। खण्डान्वयपद्धतिः एतदेव श्लोकं पश्यन्तु भवन्तः। एतत् श्लोकं द्रष्टुमर्हन्ति। प्रथमश्लोकः अस्ति जलबिन्दुनिपातेन क्रमशः पूर्यते घट सकर्म सर्वविद्यानां धनस्य च धर्मस्य च। अत्र प्रश्नः अस्ति, प्रारम्भिकसमये क्रियापदमस्ति, क्रियापदं किम् अस्ति? पूर्यते। प्रश्नः तत्र भवति कः पूर्यते इति, एकः प्रश्नः तत्र आगच्छति खण्डान्वयमध्ये। पूर्यते इति क्रियापदमस्ति, परवर्तिसमये प्रश्नः किं भवति? किं कः पूर्यते? उत्तरं भवति घटः पूर्यते। द्वितीयप्रश्नः भवति घटः केन पूर्यते? न घटः जलबिन्दुनिपातेन पूर्यते। परवर्तिसमये अस्ति जलबिन्दुः क्रमः कः अस्ति, अथवा एवं प्रकारेण प्रश्नान् कर्तुं शक्नुमः एव। अतः एतत् सर्वं किम् अस्ति? एतत् सर्वम् अस्माकं भवति खण्डान्वयपद्धतिः। इत्युक्ते प्रश्न उत्तरद्वारा एव सम्पूर्णं श्लोकं चलति एव। अन्तिमं श्लोकं पश्यन्तु, दृश्यन्ते इति क्रियापदमस्ति। के दृश्यन्ते? सज्जनाः दृश्यन्ते। सज्जनाः कथं दृश्यन्ते? सज्जनाः नारिकेलसमाकाराः दृश्यन्ते। परवर्ती प्रश्नाः सन्ति अस्ति पुनश्च अन्ये कीदृशाः भवन्ति, अन्ये कीदृशाः दृश्यन्ते, अन्ये बदरिका एव दृश्यन्ते। ते किं कुर्वन्ति? ते बहिरेव मनं हरन्ति। एवं प्रकारेण तत्र किं भवति? एवं प्रकारेण वयं छात्राणां संशयनिवारणं कर्तुं शक्नुमः एव। खण्डान्वयविधिः किम् उच्यते? प्रश्नोत्तरविधिः इति उच्यते। सारांशरूपेण वदामि, एकम् अङ्गं भवति। अस्मिन् विधौ प्रश्नाः पाठ्यविषयस्य उपरि आधारिताः भवन्ति। ये केऽपि प्रश्नाः सन्ति ते सर्वे प्रश्नाः श्लोक आधारिताः सन्ति, अतः पाठ्यविषयस्य उपरि एव आधारिताः भवन्ति। खण्डान्वयविधेः परिभाषा एवं रूपं भवति। तदर्थम् एकः श्लोकः अपि प्रसिद्धमस्ति। कर्तृकर्म क्रिया तावत् श्लोके योज्यत ततः परं किमरूपं पुरस्कृत्य तृतीयादि नियोजयेत् ल्यवन्त च तुमन्त च त्वान्त च कर्म विभूषितं खण्डान्वये पुनः प्रश्न पूर्वमन्ते प्रयोजनं प्रयोजयेत्। एवं प्रकारेण तस्य किमस्ति? एकं श्लोकं प्रसिद्धमस्ति अथवा परिभाषा अस्ति। श्लोकस्य अन्वयः एवं भवति, कर्तृकर्म क्रिया तावत् एवं सर्वान् योजनीयं। प्रारम्भिकसमये क्रियापदम्, अनन्तरम् एतेषां योजनं करणीयमेव। इदानीं केचन प्रश्नाः सन्ति, परीक्षोपयोगिनः प्रश्नाः सन्ति, तान् सम्प्रति वयम् आलोचनां कुर्मः। सम्पूर्ण अन्वय इत्युक्ते किं? खण्डान्वय किं? दण्डान्वय किं? तेषां गुणाः के सन्ति, दोषाः के सन्ति, एतेषु विषयेषु ज्ञातवन्तः एव। इदानीं प्रश्नान् अभ्यासं कुर्मः एव। अन्वयपद्धतिः कतिविधः भवति इत्युक्ते द्विविधः। एकमस्ति खण्डान्वयः, द्वितीयमस्ति दण्डान्वयः। नैकेषु स्थानेषु जनाः त्रिविधमिति अपि उल्लिखितः भवति, अन्वयव्यतिरेकः इति, किन्तु न सर्वत्र ग्राह्यः भवति, न ग्रहणयोग्यः भवति। अतः वयं द्विविधम् इति वदामः। परवर्ती प्रश्नं पश्यन्तु। अन्वयपद्धत्यां किं पाठ्यते? पद्यं, नाटकं, गद्यं, व्याकरणं। पश्यामः चेत् तत्र समुचितविकल्पः किम् अस्ति? पद्यं पाठ्यते। नाटकपाठनाय प्रत्यक्ष अथवा परोक्षपद्धतिः, गद्यं पाठनाय प्रत्यक्ष अथवा व्याकरण अनुवादपद्धतिः, व्याकरणपाठने अग्रे वयं पश्यामः आरोह अथवा अवरोह पद्धतिः इति। अतः सम्यक् विकल्पः अत्र किं भवति? पद्यम् इति। कस्यां पद्धत्यां प्रथमतः प्रधानं वाक्यम् अन्वेषणीयं? प्रत्यक्ष, परोक्ष, आरोह, अन्वय। सम्यक् विकल्पः अत्र भवन्तः ज्ञातुम् अर्हन्ति, वक्तुमपि शक्नुवन्ति। अन्वयपद्धत्यामेव प्रारम्भिकसमये प्रधानवाक्यस्य अन्वेषणं भवति। प्रत्यक्षपरोक्षमध्ये तथा आवश्यकं न भवति एव। परवर्ती प्रश्नः अस्ति, पश्यन्तु। दण्डान्वयपद्धत्याः कः एकः दोषः? दण्डान्वयपद्धत्याः दोषः एतेषु कः अस्ति? अर्थावगमने क्लेशः न भवति, सम्यक् अस्ति, दोषः नास्ति, गुणः भवति। पद्धतिः एषा निरसा भवति। अयं विकल्पः कदाचित् शुद्धं भवितुम् अर्हति, यतोहि एषा पद्धतिः शिक्षकः आगच्छति, साक्षात् श्लोकं वदति, तस्य अर्थं वदति। अतः पद्धतिः किं भवति? निरसा भवति। अतः अयं विकल्पः कदाचित् शुद्धं भवितुम् अर्हति। विषयं सम्पूर्णरूपेण ज्ञातुं शक्यते। श्लोकस्य अर्थं वदति दण्डान्वयमध्ये, अतः तत् कष्टं न भवति। श्लोकस्य भाव अवगहनं सरलतया भवति। श्लोकस्य अर्थमपि सरलतया ज्ञातुं शक्नुमः। अतः अत्र दोषः कः इत्युक्ते
एषा पद्धतिः निरसा अस्ति। विद्या किं ददाति विनयं, विनयात् किं याति पात्रताम्, एतत् कस्य पद्धत्याः क्रमः? एषा नाम प्रश्न उत्तररूपेण अस्ति। एषा कस्य पद्धत्याः गुणः अस्ति? सम्यक् विकल्पः अस्ति खण्डान्वयपद्धतिः। खण्डान्वयपद्धत्या एव कश्चन क्रमः अस्ति। किं विद्या ददाति विद्या किं ददाति विनयं ददाति, विनयात् किं याति पात्रताम् याति, एतत् खण्डान्वयपद्धत्या एव क्रमः अस्ति। परवर्ती प्रश्नं प्रति गच्छामः। पद्यपाठे छन्दोबद्धकारणात् देश आवश्यकं भवति। अन्वयस्य व्याकरणस्य छन्दस्य आरोहस्य। पश्यामः चेत् तत्र समीचीनविकल्पः किं भवति? अन्वयस्य आवश्यकं भवति एव। छन्दोबद्धकारणात् अन्वयस्य आवश्यकं भवति एव। यत्र प्रश्नोत्तरमाध्यमेन शिक्षणं भवति सा का पद्धतिः? खण्डान्वयपद्धतिः, प्रत्यक्षपद्धतिः, दण्डान्वयपद्धतिः, परोक्षपद्धतिः। पश्यामः चेत् तत्र सम्यक् विकल्पः किम् अस्ति? यत्र प्रश्नोत्तरमाध्यमेन शिक्षणं प्रचलति सा पद्धतिः भवति खण्डान्वयपद्धतिः इति। परवर्ती अस्ति पद्यपाठे छन्दोबद्धकारणात् किम् आवश्यकं भवति? अन्वयस्य व्याकरणस्य छन्दस्य आरोहस्य। यतोहि छन्द मध्ये बद्धः भवति, अतः कस्य आवश्यकम् अस्ति इत्युक्ते अन्वयस्य आवश्यकं भवति। अतः सम्यक् विकल्पः भवति अन्वयस्य इति। अन्तिमं प्रश्नं पश्यन्तु। अत्र प्रश्ने वदति कविताशिक्षादानकाले खण्डान्वयपद्धत्या आदौ किं कार्यं? कर्तृपदं, कर्मपदं, क्रियापदं, पदानां पृथक्करणं। सम्यक् विकल्पः अत्र अस्ति। यदा खण्डान्वयपद्धत्यां भवन्तः पाठयन् तस्मिन् समये प्रारम्भिकसमये क्रियापदमेव निरूपणं करोतु, तदेव सम्यक् विकल्पः भवतां कृते भवति एव। मित्राणि, एतद् अद्यतनसत्रमासीत् यत्र वयं नाम सम्पूर्णं अन्वयपद्धतिविषये चर्चां कृतवन्तः। यदि इतोपि संशयः भवति